अथ त्रयोदशोऽध्यायः श्री सद्गुरुर्वाच यः पश्येत् केशवे सर्वं तथा सर्वत्र केशवं न प्रणश्यति तस्यायम् अस्य सूपि न नश्यति सर्वत्र दृश्यमानेऽपि सच्चिदानन्दमाधवे अविद्यया विमूढास्तु वर्तन्ते नास्तिकावत् अहङ्कारविमूढाश्च ममकारेण गर्विताः कदापि नैव पश्यन्ति स्थितं सर्वत्र माधवम् अनन्यभावसन्तुष्टाः प्रेमपुष्पार्चनप्रियाः अहिंसका महात्मानो वीक्षन्ते तन्मयं जगत् कदाचित् एकनाथस्तु संयुतो यात्रिकैर्जनैः वाराणसीमा जगाम नानाक्षेत्राणि पर्यटन् स्नात्वा भागीरथे तीर्थे विश्वनाथं ददर्शः भक्तैः सङ्कीर्तनं कुर्वन् बाष्पपर्याकुले क्षणः तीर्थराजं प्रयागं च गत्वा स्नात्वा यथाविधि विठ्ठलस्य अभिषेकाय गागेयं जलमाहरत् एवं सर्वे सहचराः पवित्रं जाह्नवीजलं कुम्भेष्वादाय सानन्दम् अनुजग्मुहूर्तमेव हि विविधानि वनान्येवं नगराणि बहूनि च अतिक्रम्येव संश्रान्ताः त्वागच्छन्ति निजं पुरं पादयात्राश्रमेणापि क्षुधा चैव पिपासया संश्रान्ता यात्रिका सर्वे मरुभूमिं कुचिद्गताः आतपेनापि सन्दग्धाः तृषार्ताश्चापि यात्रिकाः गङ्गाजलं नैव पपुः चानीतं विठ्ठलाय तेगे अकस्मात् ददृशे तत्र तृषार्थो गर्दभस्तदा कण्ठस्थप्राणकोदीनः चातपेनापि पीडितः तं दृष्ट्वा गर्दभं दीनम् कृपया वैष्णवोत्तमः उवाच यात्रिकान् सर्वान् धर्मसूक्ष्मं प्रदर्शयन् एकनाथ उवाच गर्दभोऽयं तृषार्थस्तु पतितो दृश्यते खलु अयं गन्तुं न शक्नोति चान्यत्र सलिलान्तिकं तस्मात् दातव्यमस्माभिः अस्मै गङ्गाजलं त्विह एवं हि जीवकारुण्यं हरेः आराधनं ननु यात्रिका ऊचुः प्राप्नोति कर्मणा दुःखं सुखं प्राप्नोति कर्मणा स्वीयं कर्मफलं भुङ्क्ते जीवः सर्वोऽपि पण्डिता विठ्ठलस्यैव पूजायै समानीतम् इदं जलं को दद्यात् गर्दभायास्मै बुद्धिमान् पापयोनये एकनाथ उवाच अयं साक्षात् पाण्डुरङ्गो नात्र कार्या विचारणा अस्मै दास्यामि सलिलं यूयं गच्छत दुर्भगाः कारुण्यवर्जितानां वः किं पुण्यं तीर्थयात्रया सर्वत्र दृश्यते विष्णुः क्वचित् पापं न विद्यते श्री सद्गुरुर्वाच इत्युक्त्वा करुणा सिन्धुः एकनाथो महामनाः गङ्गाजलं पवित्रं तत् गर्दभाय ददौ बत पीत्वा तत्सलिलं पुण्यं प्रहर्षं प्राप्य गर्दभः उत्थाय सम्भ्रमात्तस्थौ
प्रेम भावेन संयुतः सहसान्तर्दधे तत्र गर्दभोजलपोषितः ददृशे तत्र भगवान् विठ्ठलो रुक्मिणीपतिः पीताम्बरधरश्रग्वी साक्षान्मन्मथ मन्मथः स्निग्धप्रभुर्घनश्यामः कठिन्यस्तकराम्बुजः श्रीवत्सकौस्तुभधरः चलन् मकरकुण्डलः जगन्मोहन सौन्दर्यो मन्दहासमुखम्बुजः तं दृष्ट्वा पण्डरीनाथं लोकनाथं श्रियः पतिम् आलिङ्ग्य प्रेमभावेन प्रणनाम कृताञ्जलिः भक्तश्रेष्ठं समालिङ्ग्य भगवानपि विठ्ठलः प्रेमस्निग्धेन वाक्येन तोषयामास तं प्रभुः श्रीभगवानुवाच सर्वत्र प्रेमभावेन द्वेषबुद्धिविवर्जितः मामेव पश्यसि त्वं तु सर्वव्यापिनमच्युतं तस्मादहं प्रेमभक्त्या पूजितो अनन्यनिष्ठया त्वामेव द्रष्टुमत्रापि कौतुकात् आगतोऽस्मि च मया धृतं गर्दभस्य रूपं दृष्ट्वा महामते खेदम् अस्मगमो भक्ता यदहं त्वद्वशं गतः श्रीसद्गुरुर्वाच इत्युक्त्वा विठ्ठलो विष्णुः एकनाथं सदां वरं तत्रैवान्तरधादेवो भगवान् भक्तवत्सलः एकनाथोऽपि सानन्दं प्रतिष्ठान पुरं गतः विष्णोराराधनं चक्रे प्रेम बाष्पजलेन सह श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः पंडरीनाथ महाराज की जय। इति श्री श्री कृष्ण प्रेम महाप्रभु विरचिताय श्री वैष्णव संहितायां अष्टम भागे श्री एकनाथ चरितं नाम त्रयोदशोऽध्यायः। जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।